हरिः ओङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणोनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपधिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षयः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रः प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानाम् भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः अच्युतानन्तगोविन्दो पतिः अच्युतानन्दगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः तीदम् कीर्तनीयस्य यस्य विष्णो रमिततेजसः त्रिकाले यः पठेन्नित्यम् पापम् तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रूपसङ्कटे भूतसर्पपिशाचादिभयम् नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् मुच्यते रोगात् बद्धोमुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत्प्राप्नोत्यसंशयः ऐश्वर्यम् राजसन्मानम् भक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानम् सर्वदुःखैकनाशनम् सर्वैश्वर्यप्रदं नृणाम् सर्वमङ्गलकारकम् मायावीपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमम् स्वामिपुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासायते नमः इति श्रीब्रह्माण्डपुराणे श्रीवेङ्कटेशस्तोत्रम् सम्पूर्णम्